ॐ श्री गणेशाय नमः। अथ श्री गणेशाष्टकम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसारसिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्या प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते। चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो। भवन्तं भजेऽहम् अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतत्स्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम् अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं। भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्या प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां। भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं। शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतत्स्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे। उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्या प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्गप्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद। प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्ग प्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्या प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्ग प्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतस्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड। भुजङ्ग प्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतत्स्य धन्यः सुखं शान्तिमाप्त्वाधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय। अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय। नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन्। नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय। सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ। अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं। गणेश त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि। वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं। प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्ग प्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतत्स्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्। अविद्यानिहन्त्रे सुविद्याप्रदात्रे नमो विघ्नहन्त्रे सदानन्ददात्रे उमाकान्तपुत्राय विघ्नान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमो भालचन्द्राय सिद्धिप्रदाय चिदानन्दरूपाय दुःखान्तकाय अनन्ताय शान्ताय नागान्तकाय नमस्ते नमस्तेऽन्तरायान्तकाय नमस्ते भवानी सुपुत्राय नित्यं नमस्ते सदा भक्तचित्तार्तिनाशिन् नमस्ते प्रभो ज्ञानदात्रे नमस्ते नमस्ते मनोवाञ्छितानन्ददाय सुदूर्वाङ्कुरै रक्तपुष्पर्लसन्तं सदा मोदकैर्मोदमानं गजास्यं शमीपत्रतुष्टं सुगन्धप्रियं त्वां भवाम्भोधिमग्नो भवन्तं भजेऽहम्। अनाथार्तिनाशिन् पुरारातिपुत्र मयूरेश हेरम्बहे ढुण्ढिराज विनाशाय विघ्नस्य बद्धाञ्जलिस्त्वाम् अहं प्रार्थये भक्तियुक्तो गणेश। त्वदीयाय भक्ताय दत्त्वा वरास्त्वं शुभैराशिभिः रक्ष संसार सिन्धौ अरे सिन्धुरारे दयाब्धे भवाब्धौ निमग्नं विपन्नं जनं पाहि नित्यं गणेशा त्वदीयं पदाब्जं शरण्यं प्रसीद प्रसीद प्रभो पाशपाणि वरेण्य प्रभो क्षेमदातर नमस्ते सदा प्रार्थये त्वामहं भक्तियुक्तः। प्रसीद प्रसीद प्रतापार्कदेव प्रसीद प्रसीदेकदन्त प्रभो त्वं प्रसीद प्रसीद प्रभो विघ्नहर्तः प्रसीद प्रसीद प्रभो वक्रतुण्ड भुजङ्ग प्रयाते निबद्धं मया यो गणेशाष्टकं भक्तियुक्तश्च चित्ते सदा ध्यायति स्तोत्रमेतत्स्य धन्यः सुखं शान्तिमाप्ताधिगच्छेत् स पुण्यम्।